पुत्रमसूत चैषा न्यवेदयत्सा गुरवे वसिष्ठाय येषा कदाचिन्निजपुंस्त्वकामम् तत्साधनार्थं हरमेव दध्यौ मुनिः प्रसन्नस्तमुवाच शम्भुः इलावृतं मा पुरुषः प्रयातु प्रयाति चेत् सोऽस्त्वबला तदैव एवं मया निश्चितमेव सौम्य गौर्या प्रसादाय भवान् प्रियो मे न पक्षभेदोऽत्र ममास्ति गौरी भवांश्च तृप्तौ भवतामदीयौ इतः परं तस्य मनोरपत्यं मासं पुमान् स्याद्वनिता च मासम् एवं शिवोक्तेन मनोरपत्यं लब्ध्वा च पुंस्त्वं धरणीं शशास।